अथ श्रीमद्भागवते पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे द्वादशोऽध्यायः। श्रीशुक उवाच क्वचिद्वनाशाय मनो दधद्व्रजात् प्रातः समुत्थाय वयस्य वत्सपान् प्रबोधयन् शृङ्गरवेण चारुणा विनिर्गतो वत्सपुरःसरो हरिः। तेनैव साकं पृथुकाः सहस्रशः स्निग्धाः सुषिग्वेत्र विषाणवेणवः स्वान् स्वान् सहस्रोपरि संख्ययान्वितान् वत्सान् पुरस्कृत्य विनिर्ययुर्मुदा कृष्णवत्सैरसङ्ख्यातैः यूथीकृत्य स्ववत्सकान् चारयन्तोर्भलीलाभिः विजह्रुस्तत्र तत्रः फलप्रवालस्तबक सुमनः पिच्छधातुभिः काचगुञ्जामणिस्वर्ण भूषिता अप्यभूषयन् मुष्णन्तोऽन्योन्यशिक्यादीन् ज्ञातानाराच्च चिक्षिपुः तत्रत्याश्च पुनर्दूरात् हसन्तश्च पुनर्ददुः। यदि दूरं गतः कृष्णः वनशोभेक्षणायतम् अहं पूर्वम् इति संस्पृश्य रेमिरे केचिद्वेणून् वादयन्तः ध्वान्तः शृङ्गाणि केचन केचिद्भृङ्गैः प्रगायन्तः कूजन्तः कोकिलैः परे विच्छायाभिः प्रधावन्तः गच्छन्तः साधुहंसकैः बकैरुपविशन्तश्च नृत्यन्तश्च कलापिभिः विकर्षन्तः कीशबालान् आरोहन्तश्च तैर्द्रुमान् विकुर्वन्तश्च तैः साकं प्लवन्तश्च फलाशिषु साकम्भेकैर्विलङ्घन्तः सरित्प्रस्रवसम्प्लुताः विहसन्तः प्रतिच्छायाः शपन्तश्च प्रतिस्वनान् इत्थं सतां ब्रह्मसुखानुभूत्य दास्यं गतानां परदैवतेन मायाश्रितानान्नरदारकेण साकं विजह्रुः कृतपुण्यपुञ्जाः यत्पादपांसुर्बहुजन्मकृच्छ्रतः धृतात्मभिर्योगिभिरप्यलभ्यः स एव यदृग्विषयस्वयं स्थितः किं वर्ण्यते दिष्टमतो व्रजौकसाम्। अथाघनामाभ्यपतन्महासुरः तेषां सुखक्रीडनवीक्षणाक्षमः नित्यं यदन्तर्निजजीवितेप्सुभिः पीतामृतैरप्यमरैः प्रतीक्ष्यते। दृष्ट्वार्भकानघासुरः कंसानुशिष्टः स बकीबकानुजः अयं तु मे सोदरनाशकृत्तयोः द्वयोर्ममैनं सबलं हनिष्ये। एते यदा मत्सुहृदोऽस्तिलापाः कृतास्तदा नष्टसमाव्रजौकसः प्राणे गते वर्ष्मसुकानुचिन्ता प्रजासवः प्राणभृतो हि येते इति व्यवस्या जगरं बृहद्वपुः स योजनायाममहाद्रिपीवरं धृत्वाद्भुतं व्यात्तगुहाननन्तदा पथिव्यशेतग्रसनाशयाखलः धराधरोष्ठो जलदोत्तरोष्ठो दर्याननान्तो गिरिशृङ्गदंष्ट्रः ध्वान्तान्तरास्यो वितताध्वजिह्वः परुषानिलश्वासदवेक्षणोष्णः दृष्ट्वा तन्तादृशं सर्वे मत्वा बृन्दावनश्रियं व्यात्ता जगरतुण्डेन ह्युत्प्रेक्षन्ते स्म लीलया। अहो मित्राणि गदत सत्वकूटं पुरस्थितम् अस्मत्सङ्ग्रसनव्यात्त व्यालतुण्डायतेन वा
सत्यमर्ककरारक्तम् उत्तराहनुबद्घनम् अधराहनुबद्रोधः तत्प्रतिच्छाययारुणम् प्रतिस्पर्धेते सृक्किभ्यां सव्यासव्येन गोदरे तुङ्गशृङ्गालयोऽप्येताः तद्दंष्ट्राभिश्च पश्यत आस्त्रितायाममार्गोऽयं रसनां प्रतिगर्जति येषामन्तर्गतं ध्वान्तम् एतदप्यन्तराननं दावोष्णखरवातोऽयं श्वासवद्भाति पश्यत तद्दग्धसत्त्वदुर्गन्धोऽप्यन्तरामिषगन्धवत् अस्मान् किमत्र ग्रसितान् विष्टान् अयं तथा चेद्बकवद्विनङ्क्ष्यति क्षणादनेनेति बकार्युषन्मुखं वीक्ष्योऽध्यसन्तः करताडनैर्ययुः इत्थं मिथो तथ्यमतज्ञभाषितं श्रुत्वा विचिन्त्येत्यमृषा मृषायते रक्षो विदित्वाखिलभूतहृत्स्थितः स्वानां निरोद्धुं भगवान् मनो दधे तावत्प्रविष्टास्त्वसुरोदरान्तरं परन्नगीर्णाशिशवत्सवत्साः प्रतीक्षमाणेन बकारिवेशनं हतस्वकान्तस्मरणेन रक्षसा तान्वीक्ष्य कृष्णः सकलाभयप्रदो ह्यनन्यनाथान् स्वकरादवच्युतान् दीनांश्च मृत्योर्जठराग्निघासान् घृणार्दितोद्दिष्टकृतेन विस्मितः कृत्यं किमत्रास्य खलस्य जीवनं न वा अमीषाञ्च सतां विहिंसनं द्वयं कथं स्यादिति संविचिन्त्य तत् ज्ञात्वा विशत्तुण्डमशेषदृग्हरिः तदा घनच्छदा देवाः भयाद्धाहेति चुक्रुषुः जहृषिर्ये च कंसाद्याः कौणपास्त्वघबान्धवाः तच्छ्रुत्वा भगवान् कृष्णः त्वव्ययः सार्भवत्सकं चूर्णीचिकीर्षोरात्मानं तरसा ववृधे गले ततोऽतिकायस्य निरुद्धमार्गिणो ह्युद्गीर्ण्य दृष्टेर्भ्रमतस्त्वितस्ततः पूर्णोऽन्तरङ्गे पवनो निरुद्धः मूर्धन् विनिष्पाट्य विनिर्गतो बहिः तेनैव सर्वेषु बहिर्गतेषु प्राणेषु वत्सान् सुहृदः परेतान् दृष्ट्या स्वयोत्थाप्य तदन्वितः पुनः वक्त्रान् मुकुन्दो भगवान् विनिर्ययौ पीनाहि भोगोत्थितमद्भुतं महत् ज्योतिस्वधाम्नाज्वलयद्दिशो दश प्रतीक्ष्यखेवस्थितमीश निर्गमं विवेश तस्मिन्मिषतान् दिवौकसाम् ततोऽतिहृष्टा स्वकृतो कृतार्हणं पुष्पैः सुरा अप्सरसश्च नर्तनैः गीतैः सुगा वाद्यधराश्च वाद्यकैः स्तवैश्च विप्राजयनिस्वर्णैर्गणाः तदद्भुतस्तोत्रसुवाद्यगीतिका जयादिनैकोत्सवमङ्गलस्वनान् श्रुत्वा स्वधाम्नोऽन्त्यज आगतोचिरात् दृष्ट्वा महिषस्य जगाम विस्मयम् राजन्नाजगरं चर्म शुष्कं वृन्दावनेऽद्भुतं व्रजौकसां बहुतिथं बभूवाक्रीडगह्वरम् एतत् कौमारजं कर्म हरेरात्मा हि मोक्षणं मृत्योः पौगण्डके बालाः दृष्ट्वोचुर्विस्मिता व्रजे नैतद्विचित्रं मनुजार्भमायिनः परावराणां परमस्य वेधसः अघोऽपि यत् स्पर्शनधौतपातकः प्रापात्मसाम्यन्त्वसतां सुदुर्लभं सकृद्यदङ्गप्रतिमान्तराहिता मनोमयी भागवतीं ददौ गतिं
स एव नित्यात्मसुखानुभूत्यभिव्युदस्तमायोऽन्तर्गतो हि किं पुनः। सूत उवाच इत्थं द्विजा यादवदेवदत्तः श्रुत्वा स्वरातुश्चरितं विचित्रं पप्रच्छ भूयोऽपि तदेव पुण्यं वैयासकिं यन्निगृहीतचेताः। राजोवाच ब्रह्मन् कालान्तरकृतं तत्कालीनं कथं भवेत् यत्कौमारे हरिकृतं जगुः पौगण्डकेर्भकाः। तद्ब्रूहि मे महायोगिन् परं कौतूहलं गुरो नूनमेतद्धरेरेव माया भवति नान्यथा। वयं धन्यतमालोके गुरोऽपि क्षत्रबन्धवः यत्पिबामो मुहुस्त्वत्तः पुण्यं कृष्णकथामृतं। सूत उवाच इत्थं स्म पृष्टः स तु बादरायणिः तत्स्मारितानन्तहृताखिलेन्द्रियः कृच्छ्रात् पुनर्लब्धबहिर्दृशिशनैः प्रत्याहतं भागवतोत्तमोत्तमा। इति श्रीमद्भागवते पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे 12ोऽध्यायः। अथ श्रीमद्भागवते पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे 13ोऽध्यायः। श्रीशुक उवाच साधु पृष्टं महाभागा त्वया भागवतोत्तमा यन्नूतनयसीशस्य शृण्वन्नपि कथां मुहुः। सतामयं सारभृतां निसर्गः यदर्थवाणी श्रुतिचेतसामपि प्रतिक्षणन्नव्यवदच्युतस्य यत् स्त्रिया विटानामिव साधुवार्ता। शृणुष्वावहितो राजन् अपि गुह्यं वदामि ते ब्रूयुस्निग्धस्य शिष्यस्य गुरवो गुह्यमप्युता। तथाघवदनान् मृत्योः रक्षित्वा वत्सपालकान् सरित्पुलिनमानीय भगवानिदमब्रवीत् अहोतिरम्यं पुलिनं वयस्याः स्वकेलिसम्पन्मृदुलाच्छवालुकं स्फुटत्सरोगन्धहृतालिपत्रिकध्वनिप्रतिध्वानलसद्रुमाकुलम्। अत्र भोक्तव्यमस्माभिः दिवारूढं क्षुधार्तिताः वत्साः समीपे पःपीत्वा चरन्तु शनकैस्तृणं तथेति पाययित्वार्भाः वत्सानारुध्य शाद्वले मुक्त्वा शिक्यानि बुभुजुः समं भगवता मुदा। कृष्णस्य विश्वक्पुरुराजिमण्डलैः अभ्याननाः फुल्लदृशो व्रजार्भकाः सहोपविष्टा विपिने विरेजुः छदा यथाम्भोरुहकर्णिकायाः। केचित् पुष्पैर्दलैः केचित् पल्लवैरङ्कुरैः फलैः शिग्भिस्त्वग्भिर्दृशद्भिश्च बुभुजुः कृतभाजनाः सर्वे मिथो दर्शयन्तः स्वस्वभोज्यरुचिं पृथक् हसन्तो हासयन्तश्च अभ्यवजह्रुः सहेश्वराः। बिभ्रद्वेणुं जठरपटयोः शृङ्गवेत्रे च कक्षे वामे पाणौ मसृणकवलं तत्फलान्यङ्गुलीषु तिष्ठन्मध्ये स्वपरि सुहृदो हासयन्नर्मभिः स्वैः स्वर्गे लोके मिषति बुभुजे यज्ञभुग्बालकेलिः। भारतैवं वत्सपेषु भुञ्जानेष्वच्युतात्मसु वत्सास्त्वन्तर्वने दूरं विविशुस्तृणलोभिताः। तान् दृष्ट्वा भयसन्त्रस्तान् ऊचे कृष्णोऽस्य भीभयं मित्राण्याशान्मा विरमता इहानेष्ये वत्सकानहम्। इत्युक्त्वा द्रिदरीकुञ्जगह्वरेष्वात्मवत्सकान् विचिन्वन् भगवान् कृष्णः
सपाणिकवलो ययौ अम्भोजन्मजनिस्तदन्तरगतो मायार्भकस्येषितुः द्रष्टुं मञ्जुमहित्वमन्यदपि तद्वत्सानितो वत्सपान् नीत्वान्यत्र कुरुद्वहान्तरदधात् खेवस्थितो यः पुरा दृष्ट्वाघासुरमोक्षणं प्रभवतः प्राप्तं परं विस्मयम् ततो वत्सान दृष्ट्वैत्य पुलिनेऽपि च वत्सपान् उभावपि वने कृष्णः विचिकाय समन्ततः क्वाप्यदृष्ट्वान्तर्विपिने वत्सान् पालांश्च विश्ववित् सर्वं विधिकृतं कृष्णः सहसावजगामः ततः कृष्णो मुदं कर्तुं तन्मातॄणाञ्च कस्य च उभयायितमात्मानं चक्रे विश्वकृदीश्वरः यावद्वत्सपवत्सकाल्पकवपुर्यावत्कराङ्घ्रियादिकं यावद्यष्टिविषाणवेणुदलशिग्यावद्विषु विभूषाम्बरं यावच्छीलगुणाभिधाकृतिवयो यावद्विहारादिकं सर्वं विष्णुमयं गिरोऽङ्गवदजः सर्वस्वरूपो बभौ स्वयमात्मात्मगोवत्सान् प्रतिवार्यात्मवत्सपैः क्रीडन्नात्मविहारैश्च सर्वात्मा प्राविशद्व्रजं तत्तद्वत्सान् पृथङ् नीत्वा तत्तद्गोष्ठे निवेश्य सः तत्तदात्मा भवद्राजन् तत्तत्सद्मप्रविष्टवान् तन्मातरो वेणुरवत्वरोत्थिताः उत्थाप्य दोर्भिः परिरभ्य निर्भरं स्नेहस्नुतस्तन्यपयः सुधासवं मत्वा परं ब्रह्मसुतानपाययन् ततो नृपोन्मर्दनमज्जलेपनालङ्काररक्षातिलकाशनादिभिः सल्लालितस्वाचरितैः प्रहर्षयन् सायं गतो यामयमेन माधवः गावस्ततो गोष्ठमुपेत्य सत्वरं हुङ्कारघोषैः परिहूतसङ्गतान् स्वकान् वत्सतरानपाययुः मुहुर्लिहन्त्यस्रवदौधसंपयः गोगोपीनां मातृतास्मिन् सर्वा स्नेहर्धिकां विना पुरोवदास्वपि हरेः तोकता मायया विना व्रजौकसां स्वतोकेषु स्नेहवल्याब्दमन्वहं शनैर्निस्सीमववृधे यथा कृष्णे त्वपूर्ववत् इत्थमात्मात्मनात्मानं वत्सपालमिषेण सह पालयन् वत्सपो वर्षं चिक्रीडे वनगोष्ठयोः एकदा चारयन् वत्सान् स रामो वनमाविशत् पञ्चशासु त्रियामासु हायनापूरणीष्वजः ततो विदूराच्चरतः गावो वत्सानुपव्रजं गोवर्धनाद्रिशिरसि चरन्त्यो ददृशुस्तृणं दृष्ट्वाथ तत्स्नेहवशो स्मृतात्मा स गोव्रजोत्यात्मपदुर्गमार्गः द्विपात् ककुद्ग्रीव उदास्यपुच्छः अगाद्धुङ्कृतैराश्रुपया जवेन समेत्य गावोधो वत्सान् वत्सवत्योऽप्यपाययन् गिलन्त्य इव चाङ्गानि लिहन्त्यस्वौधसंपयः गोपास्तद्रोधनायास मौघ्यलज्जोरुमन्युना दुर्गाध्वकृच्छ्रतोऽभ्येत्य गोवत्सैर्ददृशुः सुतान् तदीक्षणोत्प्रेमरसाप्लुताशयाः जातानुरागागतमन्यवोर्भकान् उदुह्यदोर्भिः परिरभ्य मूर्धनि घ्राणैरवापुः परमां मुदन्ते ततः प्रवयसो गोपाः तोकाश्लेषसु निर्वृताः कृच्छ्राच्छनैरपगताः तदनुस्मृत्युदश्रवः व्रजस्य रामः प्रेमर्धेः वीक्ष्य उत्कण्ठ्यमनुक्षणं मुक्तस्तनेष्वपत्येष्वप्यहेतुविदचिन्तयत् किमेतदद्भुतमिव
वासुदेवेऽखिलात्मनि व्रजस्य सात्मनस्तोकेष्वपूर्वं प्रेम वर्धते केयं वा कुत आयाता दैवी वा नार्युतासुरी प्रायो मायास्तु मे भर्तुः नान्या मेऽपि विमोहिनी इति संचिन्त्य दाशार्हः वत्सान् सवयसानपि सर्वानाचष्टवैकुण्ठं चक्षुषा वयुनेन सह नैते सुरेशा ऋषयो न चैते त्वमेव भासीश भिदाश्रयेऽपि सर्वं पृथक्त्वं निगमात् कथं वदेत्युक्तेन वृत्तं प्रभुणा बलोवैत् तावदेत्यात्मभूरात्ममानेन त्रुट्यनेहसा पुरोवदब्दं क्रीडन्तं ददृशे सकलं हरिं यावन्तो गोकुले बालाः सवत्साः सर्व एव हि मायाशयेशयानामे नाद्यापि पुनरुत्थिताः इत एतेऽत्र कुत्रत्याः मन्मायामोहितेतरे तावन्त एव तत्राब्दं क्रीडन्तो विष्णुना समम् एवमेतेषु भेदेषु चिरन्ध्यात्मा स आत्मभूः सत्याः के कतरेनेति ज्ञातुं नेष्टे कथञ्चन एवं सम्मोहयन् विष्णुं विमोहं विश्वमोहनं स्वयैव माययाजोऽपि स्वयमेव विमोहितः तं यान्तमोवन्नैहारं खद्योतार्चिरिवाहनि महतीतरमायैष्यं निहन्त्यात्मनि युञ्जतः तावत्सर्वे वत्सपालाः पश्यतोजस्य तत्क्षणात् व्यदृश्यन्त घनश्यामाः पीतकौशेयवाससः चतुर्भुजाः शङ्खचक्र गदा राजीवपाणयः किरीटिनः कुण्डलिनः हारिणो वनमालिनः श्रीवत्साङ्गददोरत्न कम्बुकङ्कणपाणयः नूपुरैः कटकैर्भाताः कटिसूत्राङ्गुलीयकैः आङ्घ्रिमस्तकमापूर्णाः तुलसीनवदामभिः कोमलैः सर्वगात्रेषु भूरि पुण्यवदर्पितैः चन्द्रिकाविशदस्मेरैः सारुणापाङ्गवीक्षणैः स्वकार्थानामिव रजः सत्त्वाभ्यां स्रष्टृपालकाः आत्मादिस्तम्भपर्यन्तैः मूर्तिमद्भिश्चराचरैः नृत्यगीताद्यनेकार्हैः पृथक् पृथगुपासिताः अणिमाद्यैर्महिमभिः अजाद्याभिर्विभूतिभिः चतुर्विंशतिभिस्तत्त्वैः परीतामहदादिभिः कालस्वभावसंस्कार कामकर्मगुणादिभिः स्वमहिध्वस्तमहिभिः मूर्तिमद्भिरुपासिताः सत्यज्ञानानन्तानन्द मात्रैकरसमूर्तयः अस्पृष्टभूरिमाहात्म्याः अपि ह्युपनिषदृशाम् एवं सकृद्दर्शाजः परब्रह्मात्मनोऽखिलान् यस्य भासा सर्वमिदं विभाति सचराचरं ततोति कुतुकोद्वृत्तः स्तिमितैकादशेन्द्रियः तद्धाम्नाभूदजस्तूष्णीं पूर्देव्यन्तीव पुत्रिका इतीरेशे तर्क्ये निजमहिमनि स्वप्रमितिके परत्राजातो तन्निरसनमुखब्रह्मकमितौ अनीशेऽपि द्रष्टुं किमिदमिति वा मुह्यति सति चच्छादाजो ज्ञात्वा सपदि परमोजाजवनिकाम् ततोर्वाक्प्रतिलब्धाक्षः कः परे तवदुत्थितः कृच्छ्रादुन्मील्य वै दृष्टिः आचष्टेदं सहात्मना सपद्येवाभितः पश्यन् दिशो पश्यत्पुरस्थितं बृन्दावनं जनाजीव्यद्रुमाकीर्णं समाप्रियं यत्र नैसर्गदुर्वैराः सहासन् नृमृगादयः मित्राणि वाजितावासद्रुतरुत्तर्षकादिकम्
तद्रोद्वहत्पशुपवंशशिशुत्वनाट्यं ब्रह्माद्वयं परमनन्तमगाधबोधं वत्सान् सखीनिव पुरा परितो विचिन्वत् एकं सपाणिकबलं परमेष्ठ्यचष्ट दृष्ट्वा त्वरेण निजधोरणतोऽवतीर्य पृथ्व्यां वपुः कनकदण्डमिवाभिपात्य स्पृष्ट्वा चतुर्मुकुटकोटिभिरङ्घ्रियुग्मं नत्वा मुदश्रुसुजलैरकृताभिषेकम् उत्थायोत्थाय कृष्णस्य चिरस्य पादयोः पतन् आस्ते महित्वं प्राग्दृष्टं स्मृत्वा स्मृत्वा पुनः पुनः शनैरथोत्थाय विमृज्य लोचने मुकुन्दमुद्वीक्ष्य विनम्रकन्धरः कृताञ्जलिः प्रश्रयवान् समाहितः स वेपथुर्गर्गदयैलतेलया इति श्रीमद्भागवते पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे त्रयोदशोऽध्यायः। अथ क्षमा प्रार्थना यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देवनारायण नमोऽस्तु ते। अथ भगवत्समर्पणं कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। अथ लोकक्षेम प्रार्थना सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। अथ मङ्गलं श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्।